आग्नेय पुराणे अस्य श्री वेंकटेश कवच स्तोत्र महामंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री वेंकटेश्वरो देवता ओम बीजं ह्रीं शक्तिः क्लीं कीलकम् इष्टार्थे विनियोगः ध्यायेद् वेंकटनायकं करयुगे शंखं च चक्रं मुदा चार्ये पाणियुगे वरं कटितटे विभ्राणमर्कच्छविं देवं देवशिखामणिं श्रियमधो वक्षोदधानं हरि भूषाजालमनेकरत्नखचितं दिव्यं किरीटांगदं वराह पातु मे शीर्षं केशां श्री वेंकटेश्वरः शिखामीलापतिः कर्णो ललाटं दिव्य विग्रहः नेत्रे युगांतस्थायि मे कपोले कनकांबरः नासिकामिन्दिरानाथो वक्त्रं ब्रह्मादिवन्दितः चुबुकं कामदः कंठमगस्त्याभीष्टदायकः अंसौ कंसान्तकः पातु कमटस्तनमण्डले हृत्पद्मं पात्वदीनात्मा कुक्षिं कालाम्बरद्युतिः कटिं कोलवपु पातु गुह्यं कमलकोशभृत् नाभिं पद्मापति पातु करौ कल्मषनाशनः अङ्गुलीर्हैमशैलेन्द्रो नखरानम्बरद्युतिः ऊरुतुम्बुरुगानज्ञो जानुनी शङ्खचक्रभृत् पादौ पद्मे क्षणं पातु गुल्फौ चाकशकाङ्गदः दिशो दिक्पालवन्याङ्घ्रिभार्यां पाण्डवतीर्थगः अव्यात् पुत्रान् श्रीनिवासः सर्वकार्याणि गोत्रराट् वेंकटेशः सदा पातु मद्भाग्यं देवपूजितः कुमारधारिका वासो भक्ताभीष्टाभयप्रदः शङ्खाभयप्रदाता तु शम्भुसेवितपादुकः वाञ्छितं वरदो दद्याद् वेंकटाद्रिशिखामणिः श्वेतवाराहरूपोऽयं दिनरात्रिस्वरूपवान् रक्षेन्मां कमलनाथः सर्वदा पातु वामनः श्रीनिवासस्य कवचं त्रिसन्ध्यं भक्तिमान् पठेत् तस्मिन् श्रीवेङ्कटाधीशः प्रसन्नो भवति ध्रुवम् आपत्काले जपेद्यस्तु शान्तिमायात्युपद्रवात् रोगाः प्रशमनं यान्ति त्रिर्जपेद्भानुवासरे सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् आग्नेय पुराणे अस्य श्री वेंकटेश कवच स्तोत्र महामंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः
श्री वेंकटेश्वरो देवता। ओम बीजम ह्रीं शक्ति क्लीं कीलकम् इष्टार्थे विनियोगः। ध्यायेद् वेंकटनायकं करयुगे शंखं च चक्रं मुदा, चान्ये पाणियुगे वरं कटितटे विभ्राणमर्कच्छविं। देवं देवशिखामणिं श्रियमधो वक्षोदधानं हरी। भूषाजालमनेकरत्नखचितं दिव्यं किरीटांगदं। वराह पातु मे शीर्षं केशां श्री वेंकटेश्वरः। शिखामीलापतिः कर्णोललाटं दिव्य विग्रहः। नेत्रे युगान्तस्थायि मे कपोले कनकाम्बरः। नासिकामिन्दिरानाथो वक्त्रं ब्रह्मादिवन्दितः। चुबुकं कामदः कण्ठमगस्त्याभीष्टदायकः। हंसौ कंसान्तकः पातु कमटस्तनमण्डली। हृत्पद्मं पात्वदीनात्मा कुक्षिं कालाम्बरद्युतिः। कटिं कोलवपु पातु गुह्यं कमलकोशभृत्। नाभिं पद्मापति पातु करौ कल्मषनाशनः। अङ्गुलीर्हैमशैलेन्द्रो नखरानम्बरद्युतिः। ऊरुतुम्बुरुगानज्ञो जानुनी शङ्खचक्रभृत्। पादौ पद्मे क्षणं पातु गुल्फौ चाकशकाङ्गदः। दिशो दिक्पालवन्याङ्घ्रिभार्यां पाण्डवतीर्थगः। अव्यात् पुत्रान् श्रीनिवासः सर्वकार्याणि गोत्रराट्। वेङ्कटेशः सदा पातु मद्भाग्यं देवपूजितः। कुमारधारिका वासो भक्ताभीष्टाभयप्रदः। शङ्खाभयप्रदाता तु शम्भुसेवितपादुकः। वाञ्छितं वररो दद्याद् वेङ्कटाद्रिशिखामणिः। श्वेतवाराहरूपोऽयं दिनरात्रिस्वरूपवान्। रक्षेन्मां कमलनाथः सर्वदा पातु वामनः। श्रीनिवासस्य कवचं त्रिसन्ध्यं भक्तिमान् पठेत्। तस्मिन् श्रीवेङ्कटाधीशः प्रसन्नो भवति ध्रुवम्। आपत्काले जपेद्यस्तु शान्तिमायात्युपद्रवात्। रोगाः प्रशमनं यान्ति त्रिर्जपेद्भानुवासरे। सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात्। सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात्। आग्नेयपुराणे अस्य श्रीवेङ्कटेशकवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः। श्रीवेङ्कटेश्वरो देवता। ॐ बीजं ह्रीं शक्तिः क्लीं कीलकम् इष्टार्थे विनियोगः।
ध्यायेद्वेङ्कटनायकं करयुगे शङ्खं च चक्रं मुदा चार्ये पाणियुगे वरं कटितटे विभ्राणमर्कच्छविं देवं देवशिखामणिं श्रियमधो वक्षोदधानं हरि भूषाजालमनेकरत्नखचितं दिव्यं किरीटाङ्गदं वराह पातु मे शीर्षं केशां श्रीवेङ्कटेश्वरः शिखामीळापतिः कर्णो ललाटं दिव्यविग्रहः नेत्रे युगान्तस्थायि मे कपोले कनकाम्बरः नासिकामिन्दिरानाथो वक्त्रं ब्रह्मादिवन्दितः चुबुकं कामदः कण्ठमगस्त्याभीष्टदायकः अंसौकं सान्तकः पातु कमटस्तनमण्डले हृत्पद्मं पात्वदीनात्मा कुक्षिं कालाम्बरद्युतिः कटिं कोलवपु पातु गुह्यं कमलकोशभृत् नाभिं पद्मापति पातु करौ कल्मषनाशनः अङ्गुलीर्हैमशैलेन्द्रो नखरानम्बरद्युतिः ऊरुतुम्बुरुगानज्ञो जानुनी शङ्खचक्रभृत् पादौ पद्मे क्षणं पातु गुल्फौ चाकशकाङ्गदः दिशो दिक्पालवन्याङ्घ्रिभार्यां पाण्डवतीर्थगः अव्यात्पुत्रान् श्रीनिवासः सर्वकार्याणि गोत्रराट् वेङ्कटेशः सदा पातु मद्भाग्यं देवपूजितः कुमारधारिकावासो भक्ताभीष्टाभयप्रदः शङ्खाभयप्रदाता तु शम्भुसेवितपादुकः वाञ्छितं वरदो दद्यात् वेङ्कटाद्रिशिखामणिः श्वेतवाराहरूपोऽयं दिनरात्रिस्वरूपवान् रक्षेन्मां कमलनाथः सर्वदा पातु वामनः श्रीनिवासस्य कवचं त्रिसन्ध्यं भक्तिमान् पठेत् तस्मिन् श्रीवेङ्कटाधीशः प्रसन्नो भवति ध्रुवम् आपत्काले जपेद्यस्तु शान्तिमायात्युपद्रवात् रोगाः प्रशमनं यान्ति त्रिर्जपेद्भानुवासरे सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् आग्नेयपुराणे अस्य श्रीवेङ्कटेशकवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीवेङ्कटेश्वरो देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकम् इष्टार्थे विनियोगः ध्यायेद्वेङ्कटनायकं करयुगे शङ्खं च चक्रं मुदा चार्ये पाणियुगे वरं कटितटे विभ्राणमर्कच्छविं
देवं देवशिखामणिं श्रियमधो वक्षोदधानं हरि भूषाजालमनेकरत्नखचितं दिव्यं किरीटांगदं वराह पातु मे शीर्षं केशां श्रीवेङ्कटेश्वरः शिखामीलापतिः कर्णोललाटं दिव्यविग्रहः नेत्रे युगान्तस्थायि मे कपोले कनकाम्बरः नासिकामिन्दिरानाथो वक्त्रं ब्रह्मादिवन्दितः चुबुकं कामदः कण्ठमगस्त्याभीष्टदायकः अंसौ कंसान्तकः पातु कमटस्तनमण्डले हृत्पद्मं पात्वदीनात्मा कुक्षिं कालाम्बरद्युतिः कटिं कोलवपु पातु गुह्यं कमलकोशभृत् नाभिं पद्मापति पातु करौ कल्मषनाशनः अङ्गुलीर्हैमशैलेन्द्रो नखरानम्बरज्युतिः ऊरुतुम्बुरुगानज्ञो जानुनी शङ्खचक्रभृत् पादौ पद्मे क्षणं पातु गुल्फौ चाकशकाङ्गदः दिशो दिक्पालवन्याङ्घ्रिभार्यां पाण्डवतीर्थगः अव्यात् पुत्रान् श्रीनिवासः सर्वकार्याणि गोत्रराट् वेङ्कटेशः सदा पातु मद्भाग्यं देवपूजितः कुमारधारिकावासो भक्ताभीष्टाभयप्रदः शङ्खाभयप्रदाता तु शम्भुसेवितपादुकः वाञ्छितं वरदो दद्याद् वेङ्कटाद्रिशिखामणिः श्वेतवाराहरूपोऽयं दिनरात्रिस्वरूपवान् रक्षेन्मां कमलनाथः सर्वदा पातु वामनः श्रीनिवासस्य कवचं त्रिसन्ध्यं भक्तिमान् पठेत् तस्मिन् श्रीवेङ्कटाधीशः प्रसन्नो भवति ध्रुवम् आपत्काले जपेद्यस्तु शान्तिमायात्युपद्रवात् रोगाः प्रशमनं यान्ति त्रिर्जपेद्भानुवासरे सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् आग्नेयपुराणे अस्य श्रीवेङ्कटेशकवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीवेङ्कटेश्वरो देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकम् इष्टार्थे विनियोगः ध्यायेद्वेङ्कटनायकं करयुगे शङ्खं च चक्रं मुदा चान्ये पाणियुगे वरं कटितटे बिभ्राणमर्कच्छविं देवं देवशिखामणिं श्रियमधो वक्षोदधानं हरि भूषाजालमनेकरत्नखचितं दिव्यं किरीटाङ्गदम्।
वराह पातु मे शीर्षं केशां श्री वेंकटेश्वरः शिखामीलापतिः कर्णोललाटं दिव्य विग्रहः नेत्रे युगान्तस्थायि मे कपोले कनकाम्बरः नासिकामिन्दिरानाथो वक्त्रं ब्रह्मादिवन्दितः चुबुकं कामदः कण्ठमगस्त्याभीष्टदायकः हंसौ कंसान्तकः पातु कमटस्तनमण्डली हृत्पद्मं पात्वदीनात्मा कुक्षिं कालाम्बरद्युतिः कटिं कोलवपु पातु गुह्यं कमलकोशभृत् नाभिं पद्मापति पातु करौ कल्मषनाशनः अङ्गुलीर्हैमशैलेन्द्रो नखरानम्बरज्युतिः ऊरुतुम्बुरुगानज्ञो जानुनी शङ्खचक्रभृत् पादौ पद्मे क्षणं पातु गुल्फौ चाकशकाङ्गदः दिशो दिक्पालवन्याङ्घ्रिभार्यां पाण्डवतीर्थगः अव्यात् पुत्रान् श्रीनिवासः सर्वकार्याणि गोत्रराट् वेङ्कटेशः सदा पातु मद्भाग्यं देवपूजितः कुमारधारिकावासो भक्ताभीष्टाभयप्रदः शङ्खाभयप्रदाता तु शम्भुसेवितपादुकः वाञ्छितं वररो दद्याद् वेङ्कटाद्रिशिखामणिः श्वेतवाराहरूपोऽयं दिनरात्रिस्वरूपवान् रक्षेन्मां कमलनाथः सर्वदा पातु वामनः श्रीनिवासस्य कवचं त्रिसन्ध्यं भक्तिमान् पठेत् तस्मिन् श्रीवेङ्कटाधीशः प्रसन्नो भवति ध्रुवम् आपत्काले जपेद्यस्तु शान्तिमायात्युपद्रवात् रोगाः प्रशमनं यान्ति त्रिर्जपेद्भानुवासरे सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् इति श्रीमदाग्नेयपुराणे वेङ्कटाचलमाहात्म्ये वसिष्ठनारदसंवादे वेङ्कटेशदिव्यकवचस्तोत्रनाम पञ्चदशोऽध्यायः।